मौनव्याख्या प्रकटितपरब्रह्मतत्त्वं युवानम् वर्षिष्टान्ते वसदृशिगणैरावृतं ब्रह्मनिष्ठै आचार्येन्द्रं करकलित चिन्मुद्रम् आनन्दमूर्तिम् स्वात्मारामम् मुदितवदनं दक्षिणामूर्तिमीडे विश्वन्दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतम् पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। बीजस्यान्तरिवां कुरो जगदिदं प्राङ्निर्विकल्पं पुलहु माया कल्पितदेशकालकलना वैचित्र्यचित्रीकृतम् मायावीव विजयं वयत्यपि महायोगी वयस्वेच्छया तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। यस्यैव स्फुरणं सदात्मकमसत् कल्पार्थकं भासते साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रिता यत् साक्षात्करणात् भवेन्न पुनरावृत्तिः भवाम्भोनिधौ तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये। नानाचिद्रघटोदरस्थित महादीपप्रभाभास्वरम् ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिः स्पन्दते जानामीति तमेव भान्तमनुभात्येतत् समस्तं जगत् तस्मै श्रीगुरु